शूलम् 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 त्यक्त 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 आत्मशीलम् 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 शृणिहि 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 अणुक अनुक अणुक घृणिहि कृणिहि कृणिहि पट्टिसः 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 स्पष्टसादः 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 शक्तिः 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 शालीनशक्तिः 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 कुलिशम् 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 अकुशलम् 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 कुण्ठधारः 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 कुठारः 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 दण्डः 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 चण्डत्वशून्यः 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 भवति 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 तनु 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 धनुः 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 यत्पुरस्तात् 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 सः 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 वः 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 स्तात् तात् तात् ग्रस्त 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 अशेष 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 अस्त्रगर्वः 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 रथचरणपतिः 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 कर्मणे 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 शार्मणाय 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 शूलं त्यक्तात्मशीलं शूलं त्यक्तात्मशीलं शूलं त्यक्तात्मशीलं शृणिरणुक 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 घृणिः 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 पट्टिसस्पष्टसादः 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 शक्तिशालीनशक्तिः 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 कुलिशमकुशलम् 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 कुण्ठधारः कुठारः कुण्ठधारः कुठारः कुण्ठधारः कुठारः दण्डश्चण्डत्वशून्यो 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 भवति तनु भवति तनु भवति तनु धनुर्यत्पुरस्तात् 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 सः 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 धनुर्यत्पुरस्तात् स धनुर्यत्पुरस्तात् स धनुर्यत्पुरस्तात् स वः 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 स्तात् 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 वस्तात् वस्थात् वस्थात् ग्रस्ताशेषास्त्रगर्वो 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 रथचरणपतिः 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 कर्मणे शार्मणाय कर्मणे शार्मणाय कर्मणे शार्मणाय शूलं त्यक्तात्मशीलं शृणिरणुघघृटिः पट्टिसस्पष्टसादः शूलं त्यक्तात्मशीलं शृणिरणुखघृणिः पट्टिसस्पष्टसादः शूलं त्यक्तात्मशीलं शृणिरणुखघृणिः। पट्टिशस्पष्टसादः। शक्तिशालीनशक्तिः कुलिशमकुशलं कुण्ठधारः कुठारः। शक्तिशालीनशक्तिः कुलिशमकुशलं कुण्ठधारः कुठारः। शक्तिशालीनशक्तिः कुलिशमकुशलं कुण्ठधारः कुठारः। दण्डश्चण्डत्वशून्यो भवति धनुर्यत्पुरस्तात् सवस्तात्। दण्डश्चण्डत्वशून्यो भवति तनुधनुर्यत्पुरस्तात् सवस्थात्। दण्डश्चण्डत्वशून्यो भवति तनुधनुर्यत्पुरस्तात् सवस्थात्। ग्रस्ताशेषास्त्रगर्वो रथचरणपतिः कर्मणि शार्मणाय। ग्रस्ताशेषास्त्रगर्वो रथचरणपतिः कर्मणि शार्मणाय। ग्रस्ताशेषास्त्रगर्वो रथचरणपतिः कर्मणि शार्मणाय। शूलं त्यक्तात्मशीलं शृणिरणुकघृणिः पट्टिशस्पष्टसादः। शक्तिशालीनशक्तिः कुलिशमकुशलं कुण्ठधारः कुठारः। दण्डश्चण्डत्वशून्यो भवति तनुधनुर्यत्पुरस्तात् सवस्तात्। ग्रस्ताशेषास्त्रगर्वो रथचरणपतिः कर्मणि शार्मणाय।